े सर्वशत्रुभयङ्करी भक्तेभ्यो देवी त्राहि मां शरणागतं सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते ते देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरेत्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तु ते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हरमे देवी त्राहि मां शरणागतं हूं ह्रूं करमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहिमां शरणागतं बुद्धिदेहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हरेर्देहि त्राहि मा शरणागतम् इन्द्रादिविलसद्वन्द्या वन्दिते करुणामयि तारे ताराधिनाधास्ये त्राहि मां शरणागतम् अष्टम्यां चतुर्दश्यां नवम्याम्य पटे नरः षण्मासैः सिद्धिमाप्नोति नात्राकार्या विचारणा मोक्षाद्दि लभते मोक्षं धनार्दी लभते धनम् विद्याधि लभते विद्या तर्करव्याकरणादिकम् इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडयां वापि सङ्ग्रामे याड्येदाने तथा भये य इदं पठति स्तोत्रं शुभं तस्य न संशयः शुभं तस्य न संशयः घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतं सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते याजपापहरे देवी त्राहि मां शरणागतं जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे त्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तु ते सृष्टिरूपे नमस्तुभ्यं त्राहि मां जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हरमे देवी त्राहिमां शरणागतं हूं ह्रूं करमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतं बुद्धिदेहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हरेर्देहि त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्द्या वन्दिते करुणामयि तारे ताराधिनाधास्ये त्राहि मां शरणागतम् अष्टम्यां च चतुर्दश्यां नवम्याम्य पटे नरः षण्मासैः सिद्धिमाप्नोति नात्राकार्या विचारणा मोक्षाद्धि लभते मोक्षं धना लभते धनं विद्याद्धि लभते विद्या तर्करव्याकरणादिकम् इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडयां वापि सङ्ग्रामे दाने तदा भये य इदौ स्तोत्रौ शुभं तस्य न संशयः शुभं तस्य न संशयः घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतं सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते याजपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे त्राहि मां शरणागतम् सौम्यक्रोधरे रूपे चण्डरूपे नमोऽस्तु ते सृष्टिरूपे नमस्तुभ्यं त्राहिमां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला भकता मूढतां हर मे देवी त्राहि मां शरणागतं हूं ह्रूं करमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां देहिये बुद्धिदेहीय स्वदेहि कवित्वं देहि देहि मे मूढत्वं च हरेर्देहि त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्द्या वन्दिते करुणामयि तारे ताराधिनाधास्ये त्राहि मां शरणागतौ अष्टम्यां चतुर्दश्यां नवम्याम्य पटे नरः षण्मासैः सिद्धिमाप्नोति नात्राकार्या विचारणा मोक्षाद्दी लभते मोक्षं धनार्दी लभते धनम् विद्याधि लभते विद्या तर्करव्याकरणादिकम् इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडयां वापि सङ्ग्रामे दाने तदा भये य इदं पठति स्तोत्रौ शुभं तस्य न संशयः शुभं तस्य न संशयः घोररूपे महारादे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतं सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते याजपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरेत्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तु ते सृष्टिरूपे नमस्तुभ्यम् त्राहिमां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला भकता मूढतां हरमे देवी त्राहिमां शरणागतम् हूं ह्रूं करमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहिमां शरणागतं बुद्धिदेहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हरेर्देहि त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्द्या वन्दिते करुणामयि तारे ताराधिनाधास्ये त्राहि मां शरणागतम् अष्टम्यां चतुर्दश्यां नवम्याम्य पटे नरः षण्मासैः सिद्धिमाप्नोति नात्राकार्या विचारणा मोक्षाद्दि लभते मोक्षं धनाद्दि लभते धनम् विद्याद्धि लभते विद्या तर्करव्याकरणादिकम् इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडयां वापि सङ्ग्रामे दाने तदा भये य इदं पठति स्तोत्रं शुभं तस्य न संशयः शुभं तस्य न संशयः घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतं सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते याजपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरेत्राहिमां शरणागतम् सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तु ते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतं जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हरमे देवी त्राहिमां शरणागतम् हूं ह्रूं करमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहिमां शरणागतं बुद्धिदेहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हरेर्देहि त्राहि मा शरणागतम् इन्द्रादिविलसद्वन्द्या वन्दिते करुणामयि तारे ताराधिनाधास्ये त्राहि मां शरणागतम् अष्टम्यां चतुर्दश्याम् नवम्याम्यपटे पटे नरः षण्मासैः सिद्धिमाप्नोति नात्रा विचारणा मोक्षाद्दि लभते मोक्षं धनादि लभते धनं विद्यादि लभते विद्या तर्करव्याकरणादिकम् इदं स्तोत्रं पटेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडयां वापि सङ्ग्रामे दाने तथा भये य इदं पठति स्तोत्रं शुभं तस्य न संशयः शुभं तस्य न संशयः घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो देवी त्राहि मां शरणागतं सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते याजपापहरे देवी त्राहिमां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे त्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तु ते सृष्टिरूपे नमस्तुभ्यो त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हरमे देवी त्राहिमां शरणागतं हूं ह्रूं करमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतं बुद्धिदेहि य देहि कवित्वं देहि देहि मे मूढत्वं च हरे देहि त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्द्या वन्दिते करुणामयितारे ताराधिनाधास्ये त्राहि मां शरणागतम् अष्टम्यां च चतुर्दश्यां नवम्याम्य पटे नरः षण्मासैः सिद्धिमाप्नोति नात्रा कार्या विचारणा मोक्षादि लभते मोक्षं लभते धनं विद्यादि लभते विद्यां तर्करव्याकरणादिकम् इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडयां वापि सङ्ग्रामे दाने तदा भये य इदौ पठति स्तोत्रौ शुभं तस्य न संशयः शुभं तस्य न संशयः